श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ अस्य श्रीनारायण हृदयस्तोत्र मन्त्रस्य भार्गवऋषिः अनुष्ठावछन्दः श्रीलक्ष्मीनारायणो देवता। ॐ बीजं नमः शक्तिः नारायणैति कीलकं श्रीलक्ष्मीनारायण प्रीत्यर्थे जपे पाठे च विनियोगः। ॐ नारायणः परं ज्योतिरित्यङ्गुष्ठाभ्यां नमः हृदयाय नमः। ॐ नारायणः परं ब्रह्मेति तर्जनीभ्यां नमः शिरसे स्वाहा। ॐ नारायण परो देव इति मध्यमाभ्यां नमः शिखाय बहुषट्। ॐ नारायणः परो ध्यायेति अनामिकाभ्यां नमः कवचाय हुं। ॐ नारायणः परं धामेति कनिष्ठिकाभ्यां नमः अस्त्राय फटः। ॐ नारायणः परो धर्मेति करतल करपृष्ठाभ्यां नमस्त्राय फटस्ति पुष्पं गृहीत्वा ध्यानम्। ॐ नमः सुदर्शनाय सहस्राय हुं पटः बध्नामि नमः शक्राय स्वाहा। ॐ उद्यदादित्यसङ्कासं पतवासः समाच्युतं शङ्खचक्रगदापाणिं ध्यालक्ष्मीपतिं हस्मि। ॐ नमो नारायणेति। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो दत्ता नारायण परः नारायण परो ध्याता नारायण नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परं नारायणः परो धर्म नारायण नमोऽस्तुते। नारायणः परो वैद्यो विद्या नारायणः परः विश्वं नारायणः साख्यान् नारायणः नमोऽस्तुते। नारायणादितिर्जातो जातो नारायणः शिवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रवि नारायणं तेज चन्द्रं नारायणं मह वह्निर्नारायणः सख्यान् नारायण नमोऽस्तुते। नारायणः उपास्यः स्यात् गुरुश्चारायणः परः नारायणः परो वेदो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सभ्यो नारायणः शुद्धो नारायणः नमोऽस्तुते। अथ प्रार्थना दशकम्। ॐ नारायणस्त्वमेवासि भक्तानां हृदि संस्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञानं शिरसा धृत्वा जयामि जनपावनं नानोपासनमार्गाणां भवहृद्भावबोधकः भवार्थकृद्भावभूत भावसौख्यप्रदो भव त्वन्मया मोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी त्वमेव तं पुरस्कृत्य मम कामान् समर्पय। न मे त्वदन्यस्त्रातास्ति त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पाकं पुण्यरूपकं यावत् सांसारिको भाव मनस्तो भावनात्मकः तव सिद्धिर्भवेत् सद्या सर्वथा सर्वदा विभो पापीनामहमेवाग्रय दयाळूनां त्वमग्रणीः दयनीयो मदन्यस्ति तव क्वत्र जगत्त्रयी स्वयाप्यहं न सृष्टश्चन्न शक्तव दयाळुता आमयो नैव सृष्टश्चै दौषधस्य वृथोदयः
पाप संघ परिक्रणतः पापात्मा पापरूपधृक् त्वदन्यः क्वत्र पापेभ्यः स्त्रातः मे जगति तळे त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्व मम देव देव प्रार्थना दशकं चैव मूलाष्टकमुदाहृतं य पठः शृणुया नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। श्रीं ॐ